यदेवी सर्वभूतेषु विष्णुमायेति श्रद्धिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु चेतनेत्यभिधीयते नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु निद्रारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु छायारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु जातिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु लज्जारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु दयारूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमः तस्मै नमो नमः। यदेवी सर्वभूतेषु मातृरूपेण संस्थिता
సర్వభూతేషు భ్రాంతిరూపేణ సంస్థితా నమస్తస్మై నమస్తస్మై నమస్తస్మై